विविरन्ति विसवो नमो नमो गणावयो हदे विसवो नमो नमो गणेभ्यो गणपति विसवो नमो नमो भ्रातेभ्यो भ्रातपति विसवो नमो नमो गृहेभ्यो गृहपति विसवो नमो नमो विरूपेभ्यो विश्वरूपे विसवो नमो नमः सेनाभ्यः सेनानि विसवो नमो नमो हरेभ्यो हरे विसवो नमो नमः शत्रुभ्यः संग्रहेभ्यो विसवो नमो नमो महद्भ्यो अर्वगे विसवो नमः नमस्कभ्यो रथकारे विसवो नमो नमः कुलारेभ्यः कर्मारे विसवो नमो नमो निगादेभ्यः पञ्चसे विसवो नमो नमः शनिभ्यो मृगयो विसवो नमो नमः शुभ्यः ज्योति विसवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वजोपतये च नमो नीलग्रीवाय च विधिकण्ठाय च नमः कपर्दिने च विवेकाय च नमः सहस्राय च रसधन्वने च नमो गिरिजयाय च जीविताय च नमो वेदकमाय च कुमने च नमो रत्वाय च ब्राह्मणाय च नमो बृहते च वर्गीयसे च नमो मृताय च विदे च नमो ज्ञाय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्राय च जेभ्याय च नमः ऊर्म्याय च वसन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वर्याय च नमो मध्यमाय च भगल्वाय च नमो जगन्याय च पुण्याय च नमः सौभ्याय च प्रतिशयाय च नमो जाभ्याय च केभ्याय च नमः श्लोक्याय च वसन्याय च नमः उर्याय च कल्याय च नमो वरण्याय च गक्षाय च नमः शवाय च प्रतिशर्वाय च नमः सुखेनाय च जुरताय च नमः शूराय च भवेदिने च नमो विद्मिने च कपदिने च नमो वर्मिणे च वरोदिने च नमः श्रुताय च श्रुतसेनाय च नमो गव्याय च हनन्याय च नमो ऋषवे च प्रविजाय च नमो निगङ्गिने च कुतिमते च नमस्तेग्ने कवे आयुधिने च नमः स्वायुधाय च सुतन्वने च नमः तृतीयाय च पद्याय च नमः काव्याय च नेभ्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैजन्ताय च नमः कोप्याय च बल्याय च नमो मेघ्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ग्याय च नमो वात्याय च वेग्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च शुभदये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे दहनीयसे च नमो ऋषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः भार्याय च नमः प्रकरणाय चोदरणाय च नमः सेद्याय च कुल्याय च नमः जग्याय च वेद्याय च नमः दिगत्याय च प्रभाज्याय च नमः किकोजिलाय च दयाय च नमः कप्रदिने च पुलस्तये च नमः हिरण्याय च भवत्याय च नमो भर्ज्याय च घोष्याय च नमः सल्व्याय च गेह्याय च नमो हृदयाय च वीर्याय च नमः काट्याय च गवरेश्याय च नमः शुक्याय च हर्याय च नमः पावलसयाय च नमो लोप्याय च ओर्ध्याय च नमः ऊर्व्याय च दूर्व्याय च नमः पर्णाय च पर्णजदाय च नमः विरमाणाय च दिगन्ते च नमः विगते च
विदते च नमः इकुकृत्यो धनकृत्य च वो नमो नमो वागिरिकेभ्यो देवानागुंहृदेभ्यो नमो विष्णुकेभ्यो नमो विष्णुकेभ्यो नमः आदिदेभ्यः द्रावे अन्धतस्पदे दरिद्रनीदलोहिताः सम्प्रयाणामेकावयो नामाभिर्मारो मोचनः किञ्चन ममत इमा रुद्राय तपसे कवृदिने जयप्रियाय प्रवरा महे मतिः यथा समसद्विपदे चतुष्पदे विश्वाङ्कुशङ्ग्रामे अस्मिन्ननादुरं याते रुद्रशिवा तनो जवा विश्वाः एकजी दिवारुदस्य वेगजी तया नो मृडजीवसे परिणो रुद्रसहे त्रिभिर्दोर्वेगजगन्मतिर्गायोः अवतिरामनवदसुमवीनवसोकाय तनयाय मृडामेडुजमजीव तव जीवो नः सुमना भव भरणे मृख आयुधन्निदाय कृतिं वसानः जरविनाकं विप्रदादये विकृतवयोहिता नमस्ते अस्तु भगवः यासे सहस्रगो हेतयो निस्भवन्नि भवन्तु तः सहस्राणि सहस्रगो वावस्तवेदयः तासामीशानो भगवः पराधीनामुखाकृते असञ्जाता सहस्राणि ये रुद्रातिभूम्यामादे कागो सहस्रयो यने वदन् पाणितन्मसि अस्मिन् मादरणे अन्तरिक्षे भवादिरे कागो सहस्रयो यने वदन् पाणितन्मसि नीलग्रीवाः श्रीगण्डा दिवगो रुद्रपदुराः ते कागो सहस्रयो यने वदन् पाणितन्मसि नीलग्रीवाः श्रीगण्डाः सर्वाभ्यामातरः ते कागो सहस्रयो यने वदन् पाणितन्मसि ये वृक्षे कुजगञ्जरा नीलग्रीवा विलोहितः ते कागो सहस्रयो यने वदन् पाणितन्मसि ये भूतानामधिपतयो विशिखासः कवृदिनः ते कागो सहस्रयो यने वदन् पाणितन्मसि ये वदामधिरक्षयेर्विनाहायुर्यतः ते कागो सहस्रयो यने वदन् पाणितन्मसि ये तीर्थानि प्रचरन्ति त्रिगाहस्तानि खङ्गिनः ते कागो सहस्रयो यने वदन् पाणितन्मसि येने कुविमिलन्ति मात्रे कुविवतो जनाना ते कागो सहस्रयो यने वदन् पाणितन्मसि येका वन्दज भूयागो तजदिशोरुद्राविदे कागो सहस्रयो यने वदन् पाणितन्मसि नमो सुरेभ्यो जय दिविजयगाम्बरगमिकवः देभ्यो दज प्राजेर्दज दक्षिणादज प्रदेशेर्दजो देशेर्दजोर्वाः देभ्यो नमो सुदेनो बन्धुदेनो मृडयन्तु देयं लिखोय शनो देडितमेकाञ्जं वेदत्मः नमो सुरदेभ्यो जेन्दरिक्षे ये कामादैकवः देभ्यो दश प्राजेर्दज दक्षिणा दज प्रदेशेर्दजो देशेर्दजो द्वाः देभ्यो नमो सुदेनो बन्धुदेनो मृडयन्तु देयं लिखोय शनो देडितमेकाञ्जं वेदत्मः नमो सुरदेभ्यो ये पृथिव्यां जे कामन्नमिकवः देभ्यो दश प्राजेर्दश दक्षिणा दश प्रदेशेर्दजो देशेर्दजो द्वाः देभ्यो नमो सुदेनो बन्धुदेनो मृडयन्तु देयं लिखोय शनो देडितमेकाञ्जं वेदत्मः हरि ओम् भगवते भवानी शंकराभ्यां नमः महाभिषेकं समर्पयामि शुद्धोदकम् ॐ देव सत्वा सविदोः प्रसवे यस्मिनोर्बाहुभ्यां भूष्णो हस्ताभ्यां अंगप्रोञ्छनं समर्पयामि
हरिः ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्रिणः श्वेतः श्वेताक्षोरुणसे रुद्राय वजुपतये करणाय अवलिता रुद्रा